नवग्रहस्तोत्रम्। श्रीगणेशाय नमः। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ दधीशङ्कतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। ॐ धरणीगर्भसम्भूतं विद्युत्कान्तिं समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। ॐ प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। ॐ देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवत्कारं भार्गवं प्रणमाम्यहम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ॐ पलाशपुष्पसङ्काशं कारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुपोदितः यः पठेत् सुसमाहिता दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारीन्द्रपाणां च भयदुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ता सर्वा प्रशमं यान्ति व्यासो घृतेन संशया। इति श्रीवेदव्यासविरचितं श्री आदित्यादि नवग्रहस्तोत्रं सम्पूर्णम्। श्री आदित्यादि नवग्रहार्पणमस्तु। ॐ शान्ति।